costume, very fun. अद्याहं काकसर्पयोः कथामेकां श्रावयामि। एकस्मिन् वृक्षे एकः काकः वसति स्म। तस्य नीडः अपि आसीत्। तस्मिन् नीडे काकस्य लघु लघु शावकाः अपि आसन्। तस्मिन्नेव वृक्षे अधः कोटरे एकः सर्पः वसति स्म। एकवारं किं जातं, काकः किमपि आहारम् आनयामि इति नीडात् बहिः गतवान्। सः सर्पः समयं पश्यन् आसीत्, कदा काकः बहिः गच्छति इति। यदा काकः बहिः गतः तदा सः सर्पः वृक्षस्य उपरि आरोहणं कृतवान्। नीडस्य समीपे आगत्य बुश् इति शब्दं कुर्वन् काकस्य शावकान् ग्लुं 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 इति खादितवान्। सर्वे शावकाः सर्पस्य मुखे खादित्वा पुनः कोटरे आगत्य शयनं कृतवान्। किञ्चित् कालानन्तरं काकः नीडस्य समीपे आगच्छति, पश्यति नीडे तत्र शावकाः एव न सन्ति। कुत्र गताः मम शावकाः, कुत्र गताः इति अन्वेषणं करोति, कुत्रापि नास्ति। तदा चिन्तयति, अधः सर्पः वसति खलु, एषः सर्पः एव मम शावकान् खादितवान् निश्चयेन इति ज्ञातवान् काकः। अस्तु, एवं कृतवान् खलु, अतः बहु खिन्नता जाता तस्य काकस्य। बहु रोदनं कृतवान्, इति रोदनं कृतवान्। तदा कोपेन प्रतीकारं स्वीकरोमि इति बहिः गतवान्। तदा किं जातं, तत्रैव समीपे एका नदी आसीत्। नद्याम् एका राज्ञी स्नानार्थम् आगतवती आसीत्। सा राज्ञी स्नानात् पूर्वं स्वकीयं सुवर्णकण्ठहारं नद्याः तीरे पाषाणस्य उपरि स्थापयित्वा नद्यां स्नानं कर्तुम् आरब्धवती। तदा काकः चिन्तितवान्, सुवर्णकण्ठहारम् अहम् उत्थाप्य नयामि इति सः काकः तस्याः राज्ञ्याः कण्ठहारम् उत्थाप्य नीतवान्। नीत्वा सर्पस्य कोटरः आसीत् खलु, तस्य कोटरस्य समीपे, कोटरस्य द्वारस्य समीपे एव कण्ठहारं स्थापितवान्। अत्र किं जातं, राज्ञी स्नानं कृत्वा आगतवती, आगत्य पाषाणस्य उपरि कण्ठहारस्य अन्वेषणं करोति। तत्र कण्ठहारः एव नास्ति। इतस्ततः पश्यति, कुत्रापि कण्ठहारः नास्ति। चिन्ता जाता तस्याः। सेवकानां समीपे वदति, मम कण्ठहारः कुत्र अस्ति, अन्वेषणं कुर्वन्तु, गच्छन्तु इति आदेशं करोति। सेवकाः सर्वत्र अन्वेषणं कुर्वन्ति, कुत्रापि कण्ठहारः नास्ति। किञ्चित् कालानन्तरं वृक्षस्य समीपेपि अन्वेषणम् आरब्धवन्तः। तदा सर्पस्य कोटरे सः कण्ठहारः लब्धः। कोपेन सेवकाः, एषः सर्पः राज्ञ्याः कण्ठहारस्य चौर्यं कृतवान् इति मत्वा ते सेवकाः सर्पं दण्डेन ताडयित्वा ताडयित्वा मारितवन्तः। इत्थं सर्पः मरणं प्राप्तवान्। अतः जीवने कदापि कस्यापि अहितं न करणीयम्। यदि अहितं चिन्तयामः अन्येषां, तर्हि अस्माकमपि अहितमेव भवति।
कस्यापि अहितं न करणीयम् अस्माकं सिल्डून् सङ्कटः उपवाहिनं काय कुर्वन्तु धन्यवादः पुनः मिलामः Enjoy more stories.